ओम श्री गुरुभ्यो नमः। हरि ओम। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सीदसादनं श्रीमहागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्र्यवतु वाग्देव्यै नमः। अग्निमीले पुरोहितं यज्ञस्य देवमृत्विजं होतारं रत्नधातमं विषेत्वोजेत्वा वायवस्थो वायवस्थदेवो वस्सविता प्रार्पयतु श्रेष्ठतमाय कर्मणे अग्नहायाभिवीतये गृणानो अभ्यदातये विहोता सत्सिवर्हिषि शन्नो देवीरविष्टया वो भवन्तु भीतये शय्योरविश्रवन्तु नः। पृथ्वीयाहिराजे वामवागुंगिरेण तृष्वीमनुप्रसिदिन्द्रूनानोस्तासि विद्यरक्षसस्तविष्टैः तव प्रमास आशुषा पतन्त्यनुस्पृशदुषदाशोषुचानः तपोविष्यग्ने जुह्वापतङ्गान सन्दिदो विसृज विश्वदुर्गाः प्रतिस्पशो विसृजतूर्मितमो भवापायुर्विशो अस्या अदब्धः यो नो दूरे अगशगुं सोयो अन्त्यग्ने माकिष्टे गतिरादधर्षीत् उदग्ने तिष्ठप्रत्यादनुष्वन्यमित्रागुं ओषधाधिमहेते यो नो अरादिगुं समिदान चक्रे नीचातन्दक्षरसन्नसुष्टम् ऊर्ध्वो भवप्रतिविद्याद्यस्मदाविष्कृणुष्वदैव्यान्यग्ने अवस्थिरातनुहियातु जूनां जामिमजामिं करुणीशत्रून् सदेयानादिसुमतीयविष्टय ईवते ब्रह्मणे गातुमैरत् विश्वान्यस्मै सुदिनानि रायोद्युम्नान्यर्यो विदुरो अभिद्योत् सेदग्ने अस्तु सुभगः सुधानुर्यस्वानित्येन हविषाय उक्तैः पिप्रीषति स्व आयुषि गुरोणे विश्वे तस्मै सुदिना सा सदिष्टिः अर्चामि ते सुमतिं घोष्यर्वाक्सन्ते वावाता जरतामियङ्गीः स्वस्वास्त्वा सुरतामर्जये मास्मे क्षत्राणि धारयेरनुद्यून् इरत्वा भूर्याचरेतु पद्मं दोषावस्तद्दीवागुं समनुद्यून् क्रीडन्तस्त्वा सुमनसः सपेमाभिद्युम्नादस्तिवागुं सोजनानां यस्वाश्वस्वस्सु हिरण्यो अग्नौ उपयाति वसुमता रथेन तस्य त्राता भवसि तस्य सखायस्त आदित्यमानुषजुषोषत् महोरुजामि बन्धुतावचोभिस्तन्मा पितुर्गोतमादन्वियाय त्वन्नो अस्य वचसश्चिकीर्तिहोतर्यविष्टसुक्रतो दमूनाः अस्वप्नजस्तरणयः सुषेवा अतन्द्रासो वृका अश्रमिष्टाः ये वायवः सद्रियञ्चो निषद्याग्ने तव नः पान्त्वमूर ये वायवो मामधेयन्ते अग्ने पश्यन्तो अन्धन्तुरितादरक्षन् रक्षतां सुकृतो विश्ववेदादिप्सन्त यद्रिपवो नाहदेवुः त्वया वयगुं सदन्यस्तोदास्तव प्रणीत्यश्यामवाजान् उभाशगुं सासूदयसस्त्यता ते तुष्टुया कृणुह्यक्रयाण अयाते अग्ने समिधा विदेम प्रतिस्तोमकं सश्यमानं गृहाय दहाशसो रक्षसपाह्यस्मान् द्रुहो निरो विक्रमहो अवद्यात् रक्षोगणं वाजिनमालिकर्मिमित्रं प्रतिष्ठमुपयामि शर्म शिशानो अग्ने क्रतुभिः समिद्धः सनो दिवासरिषः पातु नक्तम् दिग्ज्योतिषा बृहता भात्यग्निराविर्विश्वानि वृणुते महित्वा प्रादेवीं माया सहते दुरेवा श्रीदे शृङ्गे रक्षसे निरीक्षे उत स्वानासो दिविशन्त्वग्ने स्तिग्मायुधा रक्षसे हन्तबाहु इन्द्रमो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः इन्द्रन्नरो नेमदिता भवन्ते यत्पार्यायुजते धियस्ताः शूरो नृषादाशवशश्च कानः गोमतिव्रजेव जात्वन्नः इन्द्रियाणि शतक्रतो याते जनेषु पञ्चषु इन्द्रतानि दहावृणे अनुदेता इमः इन्द्रियाय सत्राते विश्वमनुवृत्रहत्ये अनुक्षत्रमनुसहो यजत्रेन्द्रदेवे विरुणते मुषये आयस्मिन् सप्तवासमास्तिष्ठन्ति स्वारुहो यथा वृषिर्गहीर्यश्रुतमिन्द्रस्य कर्मो अधिधिः आमासु पक्वमैरय आसूर्यगुं रोहयो दिवि कर्मन्न
सामन्तपदासु वृत्तिभिर्जुष्टं गिर्वणसे गिरः इन्द्रमित्रादिनो बृहदिन्द्रमर्के विरर्किणः इन्द्रं वाणीरनूषत गायन्ति त्वा गायत्रिणोच्यद्यर्कमर्किणः ब्रह्माणस्त्वाशतक्रतमुद्वंशमिव ये मिरे अगुम्भोमुचे प्रहरे मामनीषामोषिष्टरामन्ये सुमलिङ्गृणाना इदमिन्द्रप्रतिहव्यं गृहाय सस्याः सन्तु यजमानस्य कामाः विवेशयन्मादिशनाजजानस्तवै पुरा पार्यादिन्द्रमन्नः अगुम्भसो यत्र बीपरद्यदानो नावेव यान्तमुपये हवन्ते प्रसम्राजं प्रथममध्वराणामगुम्भोमुचं वृषभयज्ञियानाम् अपान्नपातमश्विना नयन्तमस्मिन्नरैन्द्रियं तद्दमोजः विनैन्द्रमृदो जहि नीचायच्च पृतन्यतः अधस्पदन्तमीं कृधियो अस्माकं न विदाससि इन्द्रक्षत्रमपि वाममोजो जायता वृषभशर्षणीनाम् अपानुदो जनममित्रयन्तमुरुं देवेभ्यो अकृणोरुलोकम् मृगो न भीमकुचरो गिरिष्टाः परावत आजगामा परस्याः सुगं सगंशाय पविन्द्रदिग्मं विशत्रून् ताडि विमृदोनुतस्व विशत्रूर्विमृदोनुतविवृत्रस्य हनूरुज विमन्युमिन्द्रभामिदो मित्रस्याभिदासतः त्रातारमिन्द्रममितारमिन्द्रगुं हवे हवे सुहगुं शूरमिन्द्रम् कुबेर शक्रं गुरुहूतमिन्द्रस्वस्तिनो मघवादात्मिन्द्रः माते अस्यागुं सरसावन् परिष्टावगाय भूमहरिवः परादै त्रायस्मनो मृगेभिर्वरूधैस्तव प्रियासस्सूरिषु स्याम अनवस्तेरतमश्वाय दक्षन्त्वष्टा वज्रं गुरुहूतद्युमन्तम् ब्रह्मान इन्द्रम् अहयन्तो अर्कैरवर्धयन्नये हन्तबाहु वृष्णे यत्ते वृषणो अर्कमर्चानिन्द्रग्रावाणो अदितिस्सजोषाः अनश्वासो ये पवयोरथा इन्द्रेषिता अभ्यवर्तन्तदस्यून् यदैन्द्रवयामहे ततो नो अभयं कृधि मघवञ्चक्तितवतन्न ऊतये विद्विषो विमृतो जहि स्वस्तिदा विशस्पतिर्वृत्रः विमृतो वशी वृषेन्द्रः पुरयेतु न स्वस्तिदा अभयङ्करः महागुम् इन्द्रो वज्रवाहु षोडशी शर्म यच्छतु स्वस्ति नो मघवा करोतु हन्तु पाप्मानियोऽस्मान् द्वेष्टि सजोषा इन्द्रसकनो मरुद्भिः सोमं विपवित्रहञ्चूर विद्वान् जहि शत्रुगुं रघुमृदोऽनुतस्वादाभयं कृणिः विश्वतो नः ये देवाः पुरःसदोऽग्निनेत्रा दक्षिणसदो यमनेत्रा पश्चात्सदः उत्तरसदो वरुणनेत्रा उपरिषदो बृहस्पतिनेत्रा रक्षो हणस्तेन पान्तु तेनो वन्तु तेभ्यो नमस्तेभ्यः स्वाहाग्नये रक्षोऽग्ने स्वाहा यमाय सवित्रे वरुणाय बृहस्पतये दुवस्पते रक्षोऽग्ने स्वाहा अग्निरायुष्मान् स वनस्पतिभिरायुष्मान् तेन त्वायुषायुष्मन्तं करोमि सोम आयुष्मान् स ओषधीभिरायुष्मान् स दक्षिणाभिर्ब्रह्मायुष्मत्तद्ब्राह्मणैरायुष्मन् देवा आयुष्मन्तस्ते मृतेनायुष्मन्तेन त्वायुषायुष्मन्तं करोमि यावामिन्द्रावरुणाय तव्यातनूस्तये मम गुम्भसो मुञ्चतं यावामिन्द्रावरुणा सरस्या रक्षस्या तेजस्या तनूस्तये मम गुम्भसो मुञ्चतं यो वामिन्द्रावरुणा भग्नौ सुरामस्तं वामेतेनावयजे यो वामिन्द्रावरुणा द्विपात्सु वशिषु चतुष्पात्सु गोष्ठे गृहेष्वशोषधीषु वनस्पतिषु श्रामस्तं वामेतेनावयजे अग्नेयश्चिन्यशतीन्द्रावती ममचितीमिहावः अयं मूर्धा परमेष्ठी सुवर्चा समानानामुत्तमश्लोको अस्तु भद्रं पश्यन्त उपसेतुरग्रे तपो दीक्षा ऋषयः सुवर्वितः ततः क्षत्रं बलमोजश्च जातं तदस्मै देवा अभिसन्नमन्तु गादा विधाता परमोदसन्दृक् प्रजापतिः परमेष्ठी विराजाः स्तोमाश्चन्द्रागुंसि निविलोम आहुरे तस्मै राष्ट्रमभिसन्नमाम अभ्यापत्तत्वमुपमेत साकमयगुं शास्ताधिपतिर्वो अस्तु अस्य विज्ञानमनुसगुं रवत्वमिमं पश्चादनु जीवात सर्वे अग्निर्गन्धर्वस्तस्यौषधयोऽप्सरस ऊर्जो नाम स इदं ब्रह्मक्षत्रं पादुता इदं ब्रह्मक्षत्रं पान्तु तस्मै स्वाहा ताभ्यः स्वाहा सगुंहितो विश्वधामा सूर्यो
गन्धर्वस्तस्य मरीचयोऽप्सरस आयुः सुषुम्नः सूर्यरश्मिश्चन्द्रमा गन्धर्वस्तस्य नक्षत्राण्यप्सरसो वेगुरयो विद्युः सुवर्णो यज्ञो गन्धर्वस्तस्य दक्षिणा अप्सरसस्तवा प्रजापतिर्विश्वकर्मा मनो गन्धर्वस्तस्य सामान्यप्सरसो वह्नये शिरो विश्वव्यचावातो गन्धर्वस्तस्यापो अप्सरसो बुधा भुवनस्य पदे यस्य उपरि गृहायः च सनोरा स्वाज्यानि गुम्रायस्पोषगुं सुवीर्यगुं संवत्सरीनागस्वस्तिं परमेष्यधिपतिर्मृत्युर्गन्धर्वस्तस्य विश्वमप्सरसो भुवः सुकृतिः सुबोधिर्भद्रकृत् सुवर्वान् पर्जन्यो गन्धर्वस्तस्य विद्युदोऽप्सरसो रुचो दूरे हेतिर्मृडयो मृत्युर्गन्धर्वस्तस्य प्रजा अप्सरसो वीरुवश्चारुप्रकाशीकामो गन्धर्वस्तस्यादयोऽप्सरसश्चोषयन्तीर्नाम सैदं ब्रह्मक्षत्रं पादुता इदं ब्रह्मक्षत्रं पान्तु तस्मै स्वाहा ताभ्यः स्वाहा सनो भुवनस्य पदे यस्य उपरि गृहाय च गुरुब्रह्मणे स्मै दत्ताय मयि शर्मयच्च नमो अस्तु सर्वेभ्यो एकेश पृथिवीमनो ये अन्तरिक्षे ये दिवितेभ्यः सर्वेभ्यो नमः ये दोरोचने दिवो ये वा सूर्यस्य रश्मिषु येषामप्सु सदकृतन्तेभ्यः सर्वेभ्यो नमः या इषवो या दुधानाना ये वा वनस्पति गुम्रणो ये वा वटेषु शयतेभ्यः सर्वेभ्यो नमः अयं पुरोहरिकेशः सूर्यरश्मिस्तस्य रथकृतस्य रथौजाश्च सेनानि ग्रामण्यौ पुञ्जिकस्थला च कृतस्थला च अप्सरसौ या दुधाना हेति रक्षाकुं सिप्रहेतिरयं दक्षिणा विश्वकर्मा तस्य रथस्मनश्च रथे चित्रश्च सेनानि ग्रामण्यौ मेनका च सरजन्या च अप्सरसौ दंष्णवः पशवो हेति पौरुषेयो वदप्रहेतिरयं पश्चात् विश्वव्यचास्तस्य रथप्रोतश्च समरदश्च सेनानि ग्रामण्यो प्रम्लोचन्ती चानुलोचन्ती चाप्सरसौ सर्पा हेतिर्व्याघ्रा प्रहेतिरयमुत्तरात् संयत्तसुस्तस्य सुषेणश्च सेनानि ग्रामण्यौ विश्वाची च कृताची चाप्सरसा वाको हेतिर्वातप्रहेतिरयमुपर्यर्वाक्वसुस्तस्य ताक्षश्चायतनेमिश्च सेनानि ग्रामण्या उर्वशी च पूर्वचित्तिश्चाप्सरसौ विद्युद्धेतिरवस्फूर्जन्त्रयेतिसेभ्यो नमस्ते नो मृडयन्त्रितेयं विष्मो यश्च नो द्वेष्टितं भोजं वे ददामि आशुशिशानो वृषभो न युग्मो घनाघनः क्षोभणश्च विषणीनां संक्रन्दनो निमिषैकवीरशतगुं सेना अजयत्साकमिन्द्रः संक्रन्दनेना निमिषेण जिष्णुना युक्तारेण दुश्चवनेन दुष्णुना तदिन्द्रेण जयततः ध्वन्युतो नरैषु हस्तेन वृष्णाः सैषु हस्तैषनिषङ्गिर्वशी सर्गस्रष्टा सैव इन्द्रो गणेन सकं सृष्टदित्सोमभावाहुशत्योर्ध्वदन्वा प्रतीता विरस्ताः बृहस्पते परिदीया रथेन रक्षोभामित्रागुम् अभवादमानः प्रभञ्जन्सेनाः प्रमृणो युधा जयन्नस्माकमेध्यवितागतानां गोत्रविदं गोविदं वज्रवाहुं जयन्तमज्मप्रमृणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायोरुसगुं रवध्वं बलविघ्नायस्तविरप्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्त्वा सहोजा दैत्रमिन्द्ररथमादिष्ट गोविद अभिगोत्राणि सहसा गाहमानो दायो वीरः शतमन्युरिन्द्रः दुश्चवनप्लुतनाषाढयुध्योऽस्माकं सेना अवतु प्रयुत्सु इन्द्र आसान् नेता बृहस्पतिर्दक्षिणा यज्ञः पुरयेतु सोमः देवसेनानामभिवञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य विष्णो वरुणस्य राज्ञादित्यानां मरुतागुं शर्दौद्रम् महामनसां भुवनस्य वानां घोषो देवानां जयतामुदस्तात् अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं या इषवस्ताजयन्तु अस्माकं वीरा उत्तरे भवन्तस्मानि देवा अवताहवेषु उद्दर्शयमवन्नायुधान्युत्सत्त्वनां मामकानां महागुंसि उद्वृत्रहन्वाजिनां वाजिनान्युद्रतानां जयतामेतु घोषः उपप्रेतजेता नरस्थिरावः सन्तु बाहवः इन्द्रो वः शर्म यच्छत्वना दृश्या यदा सदा अवसृष्टा परापदशरव्ये ब्रह्मसगुंसिता गच्छामित्रान् प्रविशमैषान् कञ्चनोज्झिषः मर्माणि ते वर्मभिश्चादयामि सोमस्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तन्त्वामनुमदन्तु देवाः यत्र
नक्षत्रबाणाः सम्पतन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र पुत्रः विश्वाः शर्म यच्छतु शञ्च मे मयश्च मे प्रियञ्च मे रामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे दत्ता च मे क्षेमश्च मे कृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे क्षीरञ्च मे लयश्च मरुदञ्च मे मृदञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवादुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शरणञ्च मे शूषा च मे सुदिनञ्च मे ममाग्ने वच्चो विहवेश्वन्तु वयं द्वेन्दानास्तनुवं पुषेम मह्यन्नमन्तां प्रतिशश्चतस्रस्वयाध्यक्षेण प्रतनादयेम मम देवा विहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमुरुगो ममस्तु मह्यं वातः पवतां कामे अस्मिन् मयि देवा द्रविणमायजन्तां मयि आशीरस्तु मयि देवभूतिः दैव्या होतारा मनिषन्तपूर्वे रिष्टास्यामतनुवा सुवीराः मह्यं यजन्तु मम यानि हव्याकूतिः सत्या मनसो मे अस्तु येनो मानियां कथमर्चनाहं विश्वे देवासो अधिवोचता मे देवी षडुर्वीरुणकृणोद विश्वे देवास इह वीरयध्वं माहास्महि प्रजया मातनो विर्मारदामद्विषये सोमराजन् अग्निर्मन्युं प्रतिनुदन् पुरस्ताददब्धो गोपाकरिवाहिनस्त्वं प्रत्यञ्चो यन्तु निकृतः पुनस्ते महिषाः चित्तं प्रबुधा विनेशत् दाता धातॄणां भुवनस्य यस्पतिर्देवतं सविधानमिमादिशाम् इमं यज्ञमश्विनो वा बृहस्पतिर्देवाः पान्तु यजमानन्यर्तात् गुरुव्यचानो महिषः शर्म यगुंसदस्मिन् हवे पुरुहूतः पुरुक्षो सनः प्रजायै हर्यश्वमृडयेन्द्रमानो रीरिषो मापराताः येन सपत्ना अवते भवन्तीन्द्राग्निभ्यामवमानामहेतान् वसवो रुद्रा आदित्या उपरिस्पृशं मोघ्रं चेत्रारमधिराजमक्रन् अर्वाञ्चमिन्द्रममुदो हवामहे योगो जिद्धरजिदश्वचिद्यः इमं नो यज्ञं विहवेजुषस्वास्य कुर्मो हरिवो मेदिनन्वा अग्नेर्मन्वे प्रथमस्य प्रजेतसोऽयं पाञ्चजन्यं बहवः समिन्दते विश्वस्यां ऋषिप्रविश्वां समीमहे सनो मुञ्चत्वगुंहसः यस्येदं प्राणं निविशत्यते यदि यस्य जातं जनमानं च केवलं स्तौम्यग्निन्नादितो जो हवीमि सनो मुञ्चत्वगुंहसः इन्द्रस्य मन्ये प्रथमस्य प्रजेतसो वृत्रग्नस्तोमा उपमामुभागुः यो दाशुषः सुकृतो हवमुपगन्ता सनो मुञ्चत्वगुंहसः यः सङ्ग्रामन्नयति संवशीविधेयः पुष्टानि सकुंसृजति त्रयाणि स्तौमीन्द्रन्नादितो जो हवीमि सनो मुञ्चत्वगुंहसः मन्वेवाः मित्रावरुणाथस्य वित्तगुं सत्यौजसा दृगुंहणा यन्नुते या राजानगुं सरदं यादौग्रादानो मुञ्चतमागसः यो वागुं रदरुजुरश्मिः सत्यधर्मामिदुश्चरन्तमुपयाति दूषयन् स्तौमिमित्रावरुणानादितो जो हवीमि तौ नो मुञ्चतमागसः वायोः सविदुर्विदधानि मन्महे यावान्वद्विवृतो यौ च रक्षतः यो विश्वस्य परिभूवभूवतु स्तौ नो मुञ्चतमागसः उपश्रेष्ठान आशिषो देवयोर्धर्मे अस्तिरन् स्तौमि वायुगुं सवितारन्नादितो जो हवीमि तौ नो मुञ्चतमागसः रथीतमौ रथीनामः कौतयेषु भङ्गमिष्टौ सुयमे गिरश्वैः ययोर्वान् देवौ देवेष्वनिशितमोजस्तौ नो मुञ्चतमागसः यदयातं महदगुं सूर्यायास्त्रिचक्रेण सकुं सदविच्यमानौ स्तौमि देवावश्विनौ नादितो जो हवीमि तौ नो मुञ्चतमागसः मरुतानां मन्वे अधिनो ब्रुवन्तु प्रेमां वाचं विश्वामवन्तु विश्वे आशून्भुवे सुयमानूतये तेनो मुञ्चन्वेन सह तिग्ममायुधमीदिगं सरस्वतीव्यगुं शस्त्रप्रदनासु जिष्णु स्तौमि देवान् मरुतो नादितो जो हवीमि तेनो मुञ्चन्वेन सह देवानां मन्वे अधिनो ब्रुवन्तु प्रेमां वाचं विश्वामवन्तु विश्वे आशून्भुवे सुयमानूतये तेनो मुञ्चन्वेन सह यदिदं मा विशोचति पौरुषेयेण दैव्येन स्तौमि विश्वान् देवान्नादितो जो हवीमि तेनो मुञ्चन्वेन सह
अनुनोद्यानुमतिरन्वितनुमते त्वं वैश्वानरो न ऊर्ध्या पृष्ठो दिवि ये अग्रजेतामविते विरोजो विभुगे प्रतिष्ठे अवतां वसूनां स्तौमिद्या वा पृथिवीनां विदोजो भवीमितेनो मुञ्चतमगुंहसा उर्वीरोदसी वैवकृणोदं क्षेत्रस्य पत्नी अधिनो भूयादम् स्तौमिद्या वा पृथिवीनां विदोजो भवीमितेनो मुञ्चतमगुंहसा यत्ते वयं पुरुषत्राय विष्टाविद्वागुंहश्च कृमागश्चनागः कृवीतस्मागुं अधितेरणाकाव्येनागुं शिशिष्टतो विश्ववग्ने यदा तत्त्वसवो गौर्यञ्चित्पदिशिताममुञ्चताय चत्राः ये वा त्वमस्मत्प्रमुञ्चाव्यमुं प्रतरान्नायुः समीचीनामासि प्राचीदिक्तस्यास्ते रक्षितायश्चाधिपतिर्यश्च भोक्ता ताभ्यां नमस्तौ नो नृयतां तेयं कृष्णो यश्च नो द्वेष्टितं पादं जमिवेदतां योजस्विनी नामासि दक्षिणादित्यस्यास्ते इन्द्रोऽधिपतिकृताकुराची नामासि प्रतीचीदित्यस्यास्ते सोमोऽधिपतिः स्वजोवस्ताभा नामासुरीचीदित्यस्यास्ते वरुणोऽधिपतिः स्थिरस्कराजी चक्रपत्नी नामासि बृहतीदित्यस्यास्ते बृहस्पतिरधिपतिश्वित्रो रश्मी नामासि यन्दिक्स्यास्ते यमोऽधिपतिः कल्माषग्रीवो रक्षितायश्चाधिपतिर्यश्च भोक्ता ताभ्यां नमस्तौ नो मृडयतां देयं विष्णो यश्च नो द्वेष्टितं वाजपवे ददामि एतयो नामस्ततेषां पुरो गृहा अग्निर्वैषवः सरितो हिडिम्बा नामस्ततेषां वो दक्षिणा गृहा पितरो वैषवः सगरो वज्रिणो नामस्ततेषां पश्चात् गृहा स्वप्नो वैषवो गर्भरो वस्तावानो नामस्ततेषां उत्तरात् गृहा आपो वैषवः समुद्रो हितयो नामस्ततेषां उपरि गृहा वृषं वैषवो वस्वान् प्रव्या नामस्तपाद्यवास्तेषां वह्यगृहा अन्नं वैषवो निमिषोपात नामस्तेभ्यो वो नमस्ते नो मृडयतयेयं विष्णो यश्च नो द्वेष्टितं भोजं वे ददामि शतायुधाय शतवीर्याय शतोदये विमादिशाहे शतं यो नः शरदो अधीतानिन्द्रो ने शरदि दुरितानि विश्वाः ये चत्वारः देवयाना अन्तराद्या वा पृथिवी क्रियन्ति तेषां यो अज्यानि मजीतिमावः तस्मै नो देवा परिदत्तेह सर्वे ग्रीष्मो हेमन्त उदनो वसन्तः शरद्वर्षासु विदन्नो अस्तु तेषां ऋतूनागुं शतशारदानां निवात येषामवये स्याम विदुवत्सराय परिवत्सराय संवत्सराय कृताभिर्नमः तेषां वयं सुमतौ येमियानां योगजीता महता स्याम भद्रान्नश्रेयसमनैष्टदेवास्त्वया वसेन समशीमहित्वा स नो मयो भूपितो आविशस्वसन्तो गायतनुवे स्यो नः भूतं भव्यं भविष्यत्पशत् स्वाहा नमः सामयतिर्वशत् स्वाहा नमो गायत्री त्रिष्णुजगती वशत् स्वाहा नमः पृथिव्यन्तरिक्षं द्यौर्वशत् स्वाहा नमो निर्वायुः सूर्यो वशत् स्वाहा नमः प्राणो व्यानो पानो वशत् स्वाहा नमो नमः वृष्टिर्वशत् स्वाहा नमः पिता पुत्रपौत्रो वशत् स्वाहा नमो भूर्भुवः सुवर्वशत् स्वाहा नमः इन्द्रो ददीचे अस्त्रिः पुत्राण्यर्पदिक्षः जगाननमतिर्नव इच्छन्नश्वस्येच्छिरः पर्वतेश्वरश्रितं तद्विजयसजनावती अत्रागोरमद नाम चतुर्वीक्ष्यम् इत्ताचन्द्रमसौभे इन्द्रनिकातिनो भृदे इन्द्रमर्के विरकिणः इन्द्रं वाणीरनुषद इन्द्रयुद्धयोस्सचाः संविष्णः वचोजुषाः इन्द्रो वज्रीरण्यः इन्द्रो दीर्घाय चक्षसे आसूर्यगुरो वयद्भिः विदो वयद्भिः इन्द्रराजवेशमोह सहस्रसप्तमेषु च रुद्राभिराभिरुद्धिभिः तमिन्द्रं वाजयामसि महेरुद्राय हन्तवे साक्षात्करोऽभवत् इन्द्रः सदा अनेकृतः भोगिष्ठस्वलेखितः विम्नीशोगीसौम्यः गिरावज्रो न संवृतः सबलो अनवक्षुरः ववक्षुरुग्रो हस्तुरः चक्षुषो हेते मनसो हेते वाचो हेते ब्रह्मणो हेते यो मागायुरभिलासति तमग्ने मेऽन्यामेनि कृणु यो मा
यो वाचा ब्रह्मणागायुरभिलासति तया आग्ने त्वं मेन्याम् अमुममेनिं कृणु यत्किञ्चासौ मनसा यच्च वाचा यज्ञे जुहोति यजुषा हविर्भिः तन्मृत्युर्निवृत्त्या संविधानः पुरा तिष्ठादाहुतीरस्य हन्तु यातु दानानिर्वृत्तिरादुभक्षः तेन स्यग्नन्तमृतेन सत्यम् इन्द्रेशिला आज्यमस्य मत्नन्तु मा तत्समृद्धि यतसौ करोति अन्विदेहं कृतगुं हविः यो मे घोरमचीकृतः अवाञ्चौ लौकौ बाहु अवनह्याम्यास्यम् अवनह्यामि ते बाहु अवनह्याम्यास्यम् अग्नेर्देवस्य ब्रह्मणा सर्वं देवदिशं कृतं पुरामुष्यवशत्कारात् यज्ञं देवेषु न स्मृति स्विष्टमस्माकं भूयात् मास्मान् प्रापन्नरातयः अन्तिदूरे सतो अग्ने भ्रातृव्यस्य विदासतः वशत्कारेण वज्रेण कृत्यागुं हन्निकृतामहं व्योमानक्तं दिवा सायं प्रातश्चान्नो निपीयति अध्यात्मिन्द्रवज्रेण भ्रातृव्यं पादयामसि प्राणो रक्षति विश्वमेतत् गिर्यो भूत्वा बहुधा बहूनि सैत्सर्वं व्यानशे यो देवो देवेषु विभूरन्तः आवृदूता क्षेत्रियत्वगद्वृषाः तमित्प्राणं मनसोपशिक्षत अग्रं देवानामिदमत्तुनो हविः मनसश्चिदेदं भूलं भव्यं च गुप्यते तद्धि देवेष्वग्रियम् आनयेतु पुरश्चरं सह देवैरिमगुं हवम् मनश्रेयसि श्रेयसि कर्मणि यज्ञवदिन्द्रदत् जुषदानां देवागिदगुं हविः विराट् देवी पुरोहिता हव्यवाडनपायिनी यया रूपाणि बहुधा वदन्ति वेषागुंसि देवाः परमे जनित्रे सा नो विराडनवस्फुरन्ति वाग्देवी जुषदामिदगुं हविः चक्षुर्देवानां ज्योतिरमृतेऽन्यक्तम् अस्य विज्ञानाय बहुधा विधीयते तस्य सुम्नमशीमहि मानो आसीद्विचक्षणम् आयुर्न प्रदीयताम् अनन्ताश्चक्षुषा वयम् जीवान् ज्योतिरशीमहि सुवर्ज्योतिरुदामृतम् श्रोत्रेण भद्रमुदशृण्वन्ति सत्यम् श्रोत्रेण वाचमगौरोद्यमानाम् श्रोत्रेण मोदश्च महश्च श्रूयते श्रोत्रेण सर्वादिश आशृणोमि येन प्राच्या उददक्षिणा प्रदीच्ये दिश शृण्वन्त्युत्तरात् तदिच्छोत्रं बहुदोद्यमानम् अरान्नने परिसर्वं बभूव श्रीगुंहे व्याघ्र उदया पुदाकौ विशिरग्नौ ब्राह्मणे सूर्येयाम् इन्द्रय्या देवी सुभगा जजान सा न आगन्वर्चसा संविधाना या राजन्ये दुन्दुभावायतायाम् अश्वस्य क्रनद्ये पुरुषस्य मायौ इन्द्रय्या देवी सुभगा जजान सा न आगन्वर्चसा संविधाना या हस्तिनिग्रीविनि या हिरण्ये त्रिशिरश्वेषु पुरुषेषु गोषु इन्द्रय्या देवी सुभगा जजान सा न आगन्वर्चसा संविधाना हृदे अक्षेषु वृषभस्य वाजे वाते पर्जन्ये वरुणस्य सुष्मे इन्द्रय्या देवी सुभगा जजान सा न आगन्वर्चसा संविधाना राडसि विराडसि सम्राडसि स्वराडसि इन्द्राय त्वा तेजस्वते तेजस्वन्तर्गश्रीणामि इन्द्राय त्वौजस्वतवौजस्वन्तर्गश्रीणामि इन्द्राय त्वापयस्वते पयस्वन्तर्गश्रीणामि इन्द्राय त्वायुष्मत आयुष्मन्तर्गश्रीणामि तेजोसि तत्ते प्रयच्छामि तेजस्वदस्तु मे मुखम् तेजस्वच्चिरो अस्तु मे तेजस्वान् विश्वतः प्रत्यङ् तेजसा संविवृद्धिमान् ओजोसि तत्ते प्रयच्छामि ओजस्वदस्तु मे मुखम् ओजस्वच्चिरो अस्तु मे ओजस्वान् विश्वतः प्रत्यङ् ओजसा संविवृद्धिमान् पयोसि तत्ते प्रयच्छामि पयस्वदस्तु मे मुखम् पयस्वच्चिरो अस्तु मे पयस्वान् विश्वतः प्रत्यङ् पयसा संविवृद्धिमान् आयुरसि तत्ते प्रयच्छामि आयुष्मदस्तु मे मुखम् आयुष्मच्छिरो अस्तु मे आयुष्मान् विश्वतः प्रत्यङ् आयुषा संविवृद्धिमान् इममग्न आयुषे वर्चसे कृति प्रियगं रेतो वरुणसोमराजन् मा देवास्मा अदिते शर्म यच्च विश्वे देवा जगदष्टिर्यदासत्
आयुरसि विश्वायुरसि सर्वायुरसि सर्वमायुरसि यतो वातो मनोजवाः यथा क्षरन्ति सिन्धवः तासां त्वा सर्वासागुं रुचा अभिषिञ्चामि वर्चसा समुद्र इवासि गम्मनाः सोम इवास्यदाभ्यः अग्निरिव विश्वतः प्रत्यङ् सूर्य इव ज्योतिषा विभुः अपान्यो द्रवणे रसः तमहमस्मामुष्यायणाय तेजसे ब्रह्मवर्चसाय गृह्णामि अपान्य ऊर्मौ रसः तमहमस्मामुष्यायणाय ओजसे वीर्याय गृह्णामि अपान्यो मध्यतो रसः तमहमस्मामुष्यायणाय पुष्टैः प्रजननाय गृह्णामि अपान्यो यज्ञयो रसः तमहमस्मामुष्यायणाय आयुषे दीर्घायुत्वाय गृह्णामि अहमस्मि प्रथमजातस्य पूर्वं देवेभ्यो अमृतस्य नाभिः यो मा ददाति स एव मावाः अहमन्नमन्नमदन्तमस्मि पूर्वमग्नेरभिदहत्यन्नम् यतो वासाते अहमुत्तरेषु व्याप्तमस्य पशवः सुजम्बम् पश्यन्ति धीराः प्रचरन्ति पाकाः जहाम्यन्यन्न जहाम्यन्यम् अहमन्नं वशमिच्छरामि समानमत्वं पर्येमि भुञ्जत् को मामन्नं मनुष्योदयेत पराके अन्नं नीतं लोकयेतत् विश्वैर्देवैः पितृभिर्गुप्तमन्नं यदद्यते रुप्यते यत्परोप्यते शततमीसा तनूर्मे बभूव महान्तौ च रोषकृद्बुद्धेरवक्रौ दिव्यं च कृष्णीं पृथिवीं च साकं तत्संपिबन्तो न विनन्ति वेदसः नैतद्भूयो भवति नोकनीयः अन्नं प्राणमन्नमपानमाहुः अन्नं मृत्युं तमुजीवातुमाहुः अन्नं ब्रह्माणो जलसं वदन्ति अन्नमाहुः प्रजननं प्रजानां मोहमन्नं विन्दते अप्रचेताः सत्यं ब्रवीमि वदैत्सदस्य नार्यमनं पुष्यति नो सखायं केवलागो भवति केवलादि अहं मेघस्तनयमर्वशन्नस्मि मामदन्त्यहमजन्यान् अहं सदृतो भवामि मदादित्यादि सर्वे तपन्ति देवीं वाचमजनेन्द्रियत्वात् वदन्ति अनन्तामन्तादति निर्मितां महीं यस्यां देवा अदुर्भोजनानि एकाक्षरान् द्विपदां षट्पदां च वाचं देवा उपजीवन्ति विश्वे वाचं देवा उपजीवन्ति विश्वे वाचं गन्धर्वाः पशवो मनुष्याः वाचीमा विश्वा भुवनान्यर्पिता सा नो हवञ्जुषसामिन्द्रपत्नी वागक्षरं प्रथमजातस्य वेदानां मातामृतस्य नाभिः सा नो जुषाणोपयज्ञमागात् अवन्ती देवी स्वभामेऽस्तु या ऋषयो मन्त्रकृतो मनीषिणः अन्वैच्छन् देवाः सवसाश्रमेण तान् देवीं वाचकं हविषा यजामहे सा नो ददातु सुकृतस्य लोके चत्वारि वाक्परिमिता पदानि तानि विदुर्ब्राह्मणा ये मनीषिणः गुहात्रीणि निहितानेन्द्रयन्ति तुरीयं वाचो मनुष्या वदन्ति श्रद्धयाग्निः समिद्यते श्रद्धया विन्दते हविः श्रद्धां भगस्य मूर्धनि वचसा वेदयामसि प्रियग्रश्रद्धे ददतः प्रियग्रश्रद्धे दिदासतः प्रियं भोजेषु यद्वसु इदं ममुदितं कृति यथा देवा असुरेषु श्रद्धामुग्रेषु चक्रिरे एवं भोजेषु यद्वसु अस्माकमुदितं कृति श्रद्धां देवा यजमानाः वायुगोपा उपासते श्रद्धागुं हृदयया पूत्या श्रद्धया हूयते हविः श्रद्धां प्रातर्हवामहे श्रद्धां मध्यन्दिनं परि श्रद्धागुं सूर्यस्य निमृचि श्रद्धे श्रद्धापये हमाः श्रद्धा देवानधिवस्ते श्रद्धा विश्वमिदं जगत् श्रद्धां कामस्य मातरम् अविशा वर्धयामसि ब्रह्मयज्ञानं प्रथमं पुरस्तात् विसीमतः सुरुचो वेन आवः सपुत्न्या उपमा अस्य विष्टाः सदश्च योनिमसदस्य विवः पिता विराजा मृषभोरयीनाम् अन्तरिक्षं विश्वरूप आविवेश तमर्कैरभ्यस्यन्ति वत्सं ब्रह्मसन्तं ब्रह्मणा वर्धयन्तः ब्रह्मदेवान जनयत् ब्रह्म विश्वमिदं जगत् ब्रह्मणः क्षत्रं निर्मितं ब्रह्म ब्राह्मण आत्मना अन्तरस्मिन्निमे लोकाः अन्तर्विश्वमिदं जगत् ब्रह्मैव भूतानां ज्येष्ठं तेन घोरहरिस्पर्ध
वर्धितुं ब्रह्मन् देवास्त्रयस्त्रिविंशत् ब्रह्मन्निन्द्र प्रजापति ब्रह्मणः विश्वा भूतानि नाभीनान्तः समाहिता चतस्र आशा प्रचरन्त्वग्नयः इमन्नो यज्ञं नयतु प्रजानन् घृतं पिन्वन्नजरकं सुवीरम् ब्रह्म समिद्भवत्याहुतीनाम् आगावो अग्मन्नुरभद्रमक्रन् सीदन्तु गोष्ठेरणयन्त्वस्मे प्रजापति कुरुरूपाय स्युः इन्द्राय पूर्वीर्षसो दुहाना इन्द्रो यज्वने प्रणते शिक्षति उपेद्ददाति न स्वं मुषायति भूयो भूयो रैविदस्य वर्धयन् अभिन्ने किल्ले निददाति देवीं नदानचन्द्रिन्द्रा गावो भगो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य पक्षः इमाया गावः सजनास इन्द्रः इच्छामि हृदा मनसा जितेन्द्रम् यूयं गावो मेलयता कृशञ्चित् अश्लीलं चित् कृणुता सुप्रदीकं भद्रं गृहं कृणुत भद्रवाचः बृहद्वो वयमुच्यते सभासु प्रजापति सूर्यवसुं दिशन्ति शुद्धा सुप्रभाणे पिबन्ति मावस्तेन ईशतमालशकुंसः परिमोहेति रुद्रस्य वृञ्जात् उपेतमुपवर्चनम् आसुगोषोपपृश्यताम् उपर्षवस्य रेतसि उभेन्द्र तव वीर्ये तासु सूर्या चन्द्रमसा विश्ववृत्तमा महत् तेजो वसुमद्राजतो दिवि सामात्मानाचरतः सामचार्याः ययोर्मुदनममेयादेवयोः उभावन्तो पर्यातान्याः दिवो नरश्मीकृस्तनुतोऽप्यर्णवे उभावन्ति भुवना कविक्रतु सूर्यानचन्द्राचरतो हतामति पदी द्युनद्विश्वविदा उभा दिवः सूर्या उभा चन्द्रमसा विचक्षणा विश्ववारा परिकोपावरेण्या तानोवतम् अधिमन्ता महीकृता विश्वपरि प्रधरणादरन्ता सुवर्विदा दृशे भूरिरश्मि सूर्या हि चन्द्रा वसुद्वेषदर्शता मनस्विनो भानुचरतोऽनुसन्दिवम् अस्य श्रवो नद्यः सत्त्वविभ्रति द्यावाक्षामा पृथिवी दर्शतं बभुः अस्मे सूर्या चन्द्रमसा विचक्षे सद्येकमिन्द्रचरतो विचर्तुरम् पूर्वापरं चरतो मायेतौ शिशु क्रीडन्तौ पर्यातो अध्वरम् विश्वान्यो भुवना विचष्टे विदूनन्यो विददध्यायते पुनः हिरण्यवर्णाश्रियपावकाया सानुराजा यासान् देवा शिरेणा चक्षुषा पश्यत आपो भद्रा आदित्पश्यामि नासदासीन् नो सदासीन् तदानीः नासीद्रजो नो व्योमा परो यत् किमावरीवक्रुवकस्य शर्मन् अम्बः किमासीत् गहनं गभीरम् न मृत्युरमृतं तर्हिण रात्र्या अन्न आसीत् प्रकेतः आनीतवातग्स्वदया तदेकम् तस्मात् धान्यन्न परकिञ्चनास तमासीत् तमसा गूढमग्रे प्रकेतम् सलिलकं सर्वमायुधं तुच्छेनाप्रवहितं यदासीत् तमसस्तन्महिना जायतैकं कामस्तदग्रे समवर्ततादि मनसो रेतप्रथमं यदासीत् सतो बन्धुमसति निरविन्दन् हृदिप्रतीक्ष्या कवयोपनीशा निरश्चीनो विदतो रश्मिरेषाम् अदस्मिदासी दुर्वरिस्मिदासी रेवोदा आसन् महिमान आसन् स्वधा अवस्थात् प्रयतिः परस्तात् को अद्धा वेदकैः प्रवोचत् कुत आजाता कुतय्यं विसृष्टिः अर्वाक् देवा अस्य विसर्जनाय अथा को वेद यथा बभूव इयं विसृष्टिर्यथा बभूव यदि वा ददे यदि वा न यो अस्याध्यक्षः परमे व्योमन् सो अङ्गवेद यदि वा न वेद किग्स्मिन्मनर्कवसमिषासीत् यतो द्यावा पृथिवीनिष्ठचक्षुः मनीषिणो मनसा पृच्छते दुदत् यदद्यतिष्ठद्भुवनानि धारयन् ब्रह्मवनं ब्रह्म स वृक्ष आसीत् यतो द्यावा पृथिवीनिष्ठचक्षुः मनीषिणो मनसा विब्रवीमिवः ब्रह्माद्यतिष्ठद्भुवनानि धारयन् प्रातरग्निं प्रातरिन्द्रगं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं भूषणं ब्रह्मणस्पतिं प्रातः सोममुदरुद्रगं भुवेम प्रातर्
अर्जितं भगमुग्रगुं भुवेम वयं पुत्रमतिदेव्यो विदत्ता आग्रश्चित्रं मन्यमानस्तुलश्चित् राजा चिद्यं भगं पक्षीत्याह भगप्रणेतर्भगसत्यराधः भगेमान् धियमुदवदन्नः भगप्रणोजने गोभिरश्वैः भगप्रणिर्भवन्तस्याम उतेतानि भगवन्तस्याम उत प्रवित्तोदमध्ये अन्नाः उतोदिता भगवन् सूर्यस्य वयं देवानागुं सुमतौ स्याम भग एव भगवागुं वस्तु देवाः तेन वयं भगवन्तस्याम तन्वा भग सर्वैज्यो हवीमि सनो भगपुर एताववेह समद्वरायो शशोनमन्त दधिक्रावेव शुचये पदाय अर्वाचीनं वशमिदं भगन्नः रथमिवाश्वावाजिनः आवहन्तु अश्वावतीर्गोमतीर्न उषासः वीरवतीर्सदमुच्चन्तु भद्राः कृतन्दुहाना विश्वतप्रवीणाः यूयं पादस्वस्तिभिस्सदानः अग्निर्नः पादकृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमासां विचक्षणम् अविरासञ्जुहोदन यस्य भान्तिरश्मयो यस्य केतवः यस्येमा विश्वाभुवनानि सर्वाः स कृत्तिकाविरविसंवसानः अग्निर्नो देवस्सु विते ददातु प्रजापतेरोहिणी वेदुपत्नी विश्वरूपा प्रकृति चित्रभानुः सा नो यज्ञस्य सुविते ददातु यथा जीवेम शरदः सवीराः रोहिणी देव्युदगात् पुरस्तात् विश्वारूपाणि प्रतिमोदमाना प्रजापतिं हविषा वर्धयन्ति प्रिया देवानामुपयातु यज्ञम् सोमो राजा मृगशीर्षेण आगन् शिवन्नक्षत्रं प्रियमस्य धाम आप्यायमानो बहुधा जनेषु रेतप्रजां यजमाने ददातु यत्ते नक्षत्रं मृगशीर्षमस्ति प्रियगुं राजन् प्रियतमं प्रियाणां तस्मै ते सोमः हविषा विधेम शन्नये द्विपदे शञ्चतुष्पदे आद्र्या रुद्रप्रथमानयेति श्रेष्ठो देवानां प्रतिरग्नीयानां नक्षत्रमस्य हविषा विधेम मानः प्रजागुं व्रीरिषं मोदवीरान् एहि रुद्रस्य वर्णयो नक्तु आर्द्रा नक्षत्रं शतागुं हविर्नः प्रमुच्यमानो दुरितानि विश्वाः अभागशकुं सन्नुततामरातिं पुनर्नो देव्यतिथि स्पृणोतु पुनर्वसूनः पुनरेताः यज्ञं पुनर्नो देवा अभियन्तु सर्वे पुनः पुनर्वो हविषा यजामः येवान देव्यतिथिरनर्वा विश्वस्य भद्री जगतः प्रतिष्ठा पुनर्वसु हविषा वर्धयन्ति प्रियं देवानामप्येदुपादः बृहस्पतिः प्रथमं जायमानः तिष्यन्नक्षत्रमभिसम्बभूव श्रेष्ठो देवानां प्रतनासु जिष्णो दिशो न सर्वा अवयन्नो अस्तु तिष्यः पुरस्तादुतमध्यतो नः बृहस्पतिर्नः परिपातु पश्चात् बाधेतान् द्वेषो वयं कृणाम् सुवीर्यस्य पदयस्याम इदगं सर्वेभ्यो हविरस्तु जुष्टम् आश्रेषा येषामनुयन्ति चेतः ये अन्तरिक्षं पृथिवीं क्षयन्ति तेन सर्पासो अवमागमिष्ठाः ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्रेषा अनुयन्ति कामम् तेभ्यः सर्पेभ्यो मधुमञ्जुहोमि उपहूता पितरो ये मगासु मनोजवसस्रुतसुहृत्याः तेनो नक्षत्रे हवमागमिष्ठाः स्वदाभिर्यज्ञं प्रयतञ्जुषन्ताम् ये अग्निगर्ता ये अग्निगर्ताः ये मुल्लोकं पितरः क्षियन्ति यागश्च विद्मयागं कुचनः प्रविद्म मगासु यज्ञगं सुकृतञ्जुषन्ताम् गवां पतिः फल्गुनी नाम सित्वं तदर्यमं वरुणमित्रचारु तन्त्वावयगं सनितारगं सनीनाम् जीवा जीवन्तं वसंविषेम ये नेमा विश्वा भुवनानि सञ्जिता यस्य देवा अनुसंयन्ति चेतः अर्यमा राजा जरस्तु विष्मान् फल्गुनीनां विषोरोरवीति श्रेष्ठो देवानां भगवो भगासि तद्वा विदुः फल्गुनी तस्य वित्तात् अस्मभ्यं क्षत्रमजरगं सुवीर्यम् गोमदश्वोतसन्दुदेह भगोपदाता भगैप्रदाता भगो देवी फल्गुनीराविवेश भगस्येतमसमङ्गमेम यत्र देवैः सतमादं मदेम आयातु देवः सवितोपयातु हिरण्ययेन सुहृता रथेन वहनहस्तगं सुभगं विद्मनापसं प्रयच्छन्तं पौरिं पुण्यमच्च हस्तप्रयच्छ त्वं कृतं वसीयः दक्षिणेन प्रतिगृह्णीमयेन
दातारमद्य सविता विधेय यो नो हस्ताय प्रसुवाति यज्ञं त्वष्टा नक्षत्रमभ्येति चित्रां शुभगुं संयुवतिगुं रोचमानां निवेशयन्नमृतान्मर्त्यागश्च रूपाणि विपुंसन् भुवनानि विश्वा तन्नस्त्वष्टा तदु चित्रा विचष्टां तन्नक्षत्रं भूरिदा अस्तु मह्यं तन्न प्रजां वीरवतीगुं सनोतु गोविर्नो अश्वैः समनक्तु यज्ञं वायुर्नक्षत्रमभ्येति निश्यां तिग्मशृङ्गो वृषभो रोरुवाणः समीरयन् भुवनामातरिष्वा अपद्वेषागुं सिन्धुतामरातीः तन्नो वायुस्तदु निष्ट्या शृणोतु तन्नक्षत्रं भूरिदा अस्तु मह्यं तन्नो देवासो अनुजानन्तु कामं यथा तरेम दुरितानि विश्वाः दूरमस्मच्छत्रवो यन्तु भीताः तदिन्द्राग्नि कृणुतां तद्विशाखे तन्नो देवा अनुमोदन्तु यज्ञं पश्चात् पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठा इन्द्राग्नि भुवनस्य गोपौ विशूषशत्रूनपाठमानौ अपचक्षुरन्नुदतामरातिं पूर्णा पश्चादुदपूर्णा पुरस्तात् उन्मत्यतः पौर्णमासीजिकाय तस्यां देवादिसंवसन्तः उत्तमेनाकह्यमादयन्तां पृथिवी सुवर्चा युवतिसशोषाः पौर्णमाश्रुतगाच्छोभमानाम् आप्याययन्ति दुरितानि विश्वाः गुरुन्दुहान् यजमानाय यज्ञं हृद्यास्महव्यै नमसोपसद्य मित्रं देवं मित्रदेयन्नो अस्तु अनुराधान् हविषा वर्धयन्तः शरञ्जीवेव शरदस्य वीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधासैर्यद्वदन्ति तन्मित्रयेति पतिभिर्देवयानैः हिरण्यैर्विदधैरन्तरिक्षे इन्द्रो ज्येष्ठामनुनक्षत्रमेति यस्मिन् वृत्रं वृत्रतूर्ये ददार तस्मिन् वयममृतं दुहानाः सुतन्तरेम दुरितं दुरिष्टिं पुरन्दराय वृषभाय कृष्णवे आषाढाय समानाय मीडुषे इन्द्राय ज्येष्ठामधुमद्दुहाना गुरुं कृणोतु यजमानाय लोकं मूलं प्रजां वीरवतीं विधेय पराचेतु निर्वृतिः परा च गोभिर्नक्षत्रं पशुभिः समक्तम् अहर्भूयात् यजमानाय मह्यम् आर्नो अद्य सुविदे दधातु मूलं नक्षत्रमिति यद्वदन्ति पराचीं वाचा निर्वृतिर्नुदामि शिवं प्रजायै शिवमस्तु मह्यं या दिव्या आपवयसा सम्बभूवुः या अन्तरिक्ष उतपार्थिवीर्याः यासामषाढा अनुयन्ति कामम् तान् आपश्यग्रस्यो न भवन्तु याश्च कूप्या याश्च नाद्याः समुद्र्याः याश्च वैशन्तीरुतप्रासचीर्याः यासामषाढा मधुभक्षयन्ति तान् आपश्यग्रस्यो न भवन्तु तन्नो विश्वे उपशृण्वन्तु देवाः तदषाढा अभिसंयन्तु यज्ञं तन्नक्षत्रं प्रदतां पशुभ्यः ऋषिर्वृष्टिर्यजमानाय कल्पतां शुभ्रा कन्या युवतयः सुपेशसः कर्मकृतः सुकृतो वीर्यावतीः विश्वान् देवान् हविषा वर्धयन्ति आषाढा कामोपयान्तु यज्ञं यस्मिन् ब्रह्मा विधयत् सर्वमेतद् अमुञ्च लोकमिदमुञ्च सर्वं तन्नो नक्षत्रमभिजिद्विजित्य श्रियन्दधार्पगणीयमानम् उभौ लोकौ ब्रह्मणा सञ्चितेमौ तन्नो नक्षत्रमभिजिद्विचष्टाम् तस्मिन् वयं प्रदनात् सञ्जयेम तन्नो देवासो अनुजानन्तु कामम् शृण्वन्ति श्रोणामृतस्य गोपाम् पुण्यामस्या उपशृणोमि वाचम् महीं देवी विष्णुपत्नीमयूर्याम् प्रतीचीमेनागुं हविषा यजामः त्रेधा विष्णुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षम् अश्रोणैति श्रवयुज्यमाना पुण्यग्विश्लोकं यजमानाय कृण्वति अष्टौ देवा वसवः सोम्यासः चतस्रो देवी रजराश्रविष्ठाः ते यज्ञं पान्तु रजसः परस्तात् संवत्सरेणमृतग् स्वस्ति यज्ञन्नः पान्तु वसवः पुरस्तात् दक्षिणतो वियन्तु श्रेष्ठाः पुण्यं नक्षत्रमपि संविशाम मानो अरातिरकशकुंसागन् क्षत्रस्य राजा वरुणोऽधिराजः नक्षत्राणागुं शतविषग्वसिष्ठः तौ देवेभ्यः कृणुतो दीर्घमायुः
शतकं सहस्राभेषजानि दत्तः यज्ञन्नो राजा वरुणोपयातु तन्नो विश्वे अभिसंयन्तु देवाः तन्नो नक्षत्रगं शतविषज्जुषाणं दीर्घमायुः प्रतिरद्भेषजानि अजयेकपादुदगात् पुरस्तात् विश्वाभूतानि प्रतिमोदमानः तस्य देवाः प्रसंयन्ति सर्वे रोष्टपदासो अमृतस्य गोपाः विराजमानः समिधान उग्रः आन्तरिक्षमनुगतगन्ध्यां रघुं सूर्यं देवमजमेकपादं प्रोष्टपदासो अनुयन्ति सर्वे अहिर्बुद्धिः प्रथमानयेति श्रेष्ठो देवानामुतमानुषाणां तं ब्राह्मणा सोमपा सोम्यासः रोष्टपदासो अभिरक्षन्ति सर्वे चत्वार एकमपि कर्म देवाः रोष्टपदासेन्द्रियान् वदन्ति ते बुद्धियं परिषद्यग्रस्तुवन्तः अहिगुं रक्षन्ति नमसोपसद्य पूषा देवत्यन्वेति पन्थाः पुष्टिपदी पशुभा वाजपस्त्यौ इमानि हव्या प्रेताजुषाणां सुगैर्नो यानिर्वयातां यज्ञं शूद्रान् पशून् रक्षतु देवदीनः गावो नो अश्वागुम् अन्वेतु पूषा अन्नगुं रक्षन्तौ बहुधा विरूपं वाजगुं सनुतां यजमानाय यज्ञं तदश्विनावश्वयुजोपयातां सुभङ्गमिष्टौ सुयमे विरश्वैः स्वन्नक्षत्रगुं हविषा यजन्तौ मध्वा सम्पृक्तौ यजुषा समक्तौ यो देवानां विषजौ हव्यवाहौ विश्वस्य दूतावमृतस्य गोपौ तौ नक्षत्रं जुषाणोपयातां नमोऽश्विभ्यां कृणुमोऽश्वयुभ्याम् अपवाप्मानं भरणीर्भरन्तु तद्यमो राजा भगवान् विचष्टां लोकस्य राजा महतो महान् हि सुगन्धः पन्थामवयं कृणोतु यस्मिन् नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषा यजाम अपपाप्मानं भरणीर्भरन्तु निवेशनी सङ्गमनी वसूनां विश्वारूपाणि वसून्यावेशयन्ति सहस्रवोषगुं सुभगाराणासानागन्वर्चसा संविधाना यते देवा अददुर्भागते यमावास्ये संवसन्तो महित्वा सानो यज्ञं विप्रिहि विश्ववारेरयिन्नो देहि सुभगे सुवीरम् नमो नमो भवनिजायमानोन्नां केतुर्षसामेत्यग्रे भागं देवेभ्यो विददात्यायन्त चन्द्रमास्य दीर्घमायुः यमादित्या अगुंशुमाप्यायन्ति यमक्षितमक्षितयः पिबन्ति तेन नो राजा वरुणो बृहस्पतिराप्यायन्तु भुवनस्य गोपाः ये विरूपे समनसा संजयन्ति समानं तन्तुं परिदातनाते विभूग्रहु अनुभु विश्वतो भुवे तेनो नक्षत्रे हवमागमेतं वयं देवी ब्रह्मणा संविधानाः सुरत्नासो देववीतिं दधानाः अहोरात्रे हविषा वर्धयन्तः अधिपाप्मानमधिमुद्यागमेम पृथ्वीव दृश्यायति युच्छन्ति दुविधा दिवः अपो मही वृणते चक्षुषा तमो ज्योतिष्णोति सुन्दरी बुधुस्त्रिया सजते सूर्यः स च उद्यन्नक्षत्रमच्चिमत् तवेदुषो सूर्यस्य च संभक्तेन गमेमहि तन्नो नक्षत्रमच्चिमत् भानुमत्तेज उच्चरत् उपयज्ञमिहागमत् प्रनक्षत्राय देवाय इन्द्रायेन्दुं हवामहे सनः सविता सुवत्सनिं पुष्टिदां वीरवत्तमम् उदुत्यं चित्रम् अदितिर्नो उरुष्यतु महीमोषमादरम् इदं विष्णुप्रदकृष्णो अग्निर्मूर्धा भुवः अनुमोद्यानुमतिरन्विदनुमते त्वम् अव्यवाहसुश्रीषम् अग्नये स्वाहा कृत्तिकाभ्य स्वाहा अम्बायै स्वाहा दुलायै स्वाहा नितन्त्यै स्वाहा प्रयन्त्यै स्वाहा मेघयन्त्यै स्वाहा वर्षयन्त्यै स्वाहा चूर्णिकायै स्वाहा प्रजापतये स्वाहा रोहिण्यै स्वाहा रोचमानायै स्वाहा प्रजाभ्य स्वाहा सोमाय स्वाहा मृगशीर्षाय स्वाहा इन्वकाभ्य स्वाहा औषधीभ्य स्वाहा राज्याय स्वाहा विजित्यै स्वाहा रुद्राय स्वाहा रुद्रायै स्वाहा बिम्बमानायै स्वाहा पशुभ्य स्वाहा अदित्यै स्वाहा पुनर्वसुभ्यां स्वाहा भूत्यै स्वाहा प्रजात्यै स्वाहा बृहस्पतये स्वाहा दिशाय स्वाहा ब्रह्म
पितृभ्यः स्वाहा मगाभ्यः स्वाहा नगाभ्यः स्वाहा गदाभ्यः स्वाहा रुदतीभ्यः स्वाहा अर्यम्णे स्वाहा फल्गुनीभ्यः स्वाहा पशुभ्यः स्वाहा भगाय स्वाहा फल्गुनीभ्यः स्वाहा श्रेष्ठ्याय स्वाहा सवित्रे स्वाहा हस्ताय स्वाहा ददते स्वाहा प्रणते स्वाहा प्रयच्छते स्वाहा प्रतिगृह्णते स्वाहा त्वष्ट्रे स्वाहा चित्रायै स्वाहा चैत्राय स्वाहा प्रजायै स्वाहा वायवे स्वाहा निश्चायै स्वाहा कामचाराय स्वाहा विजित्यै स्वाहा इन्द्राग्निभ्याग स्वाहा विशाखाभ्याग स्वाहा श्रेष्ठ्याय स्वाहा विजित्यै स्वाहा पौर्णमास्यै स्वाहा कामाय स्वाहा गत्यै स्वाहा मित्राय स्वाहा अनुराधेभ्यः स्वाहा मित्रधेयाय स्वाहा विजित्यै स्वाहा इन्द्राय स्वाहा ज्येष्ठाय स्वाहा ज्येष्ठ्याय स्वाहा विजित्यै स्वाहा प्रजापतये स्वाहा मूलाय स्वाहा प्रजायै स्वाहा अभ्य स्वाहा षाणाभ्य स्वाहा समुद्राय स्वाहा कामाय स्वाहा अभिजित्यै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा षाणाभ्य स्वाहा अनवदय्याय स्वाहा जित्यै स्वाहा ब्रह्मणे स्वाहा विजिते स्वाहा ब्रह्मलोकाय स्वाहा विजित्यै स्वाहा विष्णवे स्वाहा शोणाय स्वाहा शोकाय स्वाहा सुताय स्वाहा वसुभ्य स्वाहा सविष्ठाभ्य स्वाहा अग्राय स्वाहा परीत्यै स्वाहा वरुणाय स्वाहा शतविषजे स्वाहा वेषजेभ्य स्वाहा अजायैकपदे स्वाहा प्रोषपदेभ्य स्वाहा तेजसे स्वाहा ब्रह्मवर्चसाय स्वाहा अहे बुद्धियाय स्वाहा प्रोषपदेभ्य स्वाहा प्रतिष्ठायै स्वाहा ऊष्णे स्वाहा रेवत्यै स्वाहा पशुभ्यः स्वाहा अश्विभ्याग स्वाहा श्वयुभ्याग स्वाहा श्रोत्राय स्वाहा श्रुत्यै स्वाहा यमाय स्वाहा वरणीभ्यः स्वाहा राज्याय स्वाहा विजित्यै स्वाहा अमावास्यायै स्वाहा कामाय स्वाहा गत्यै स्वाहा चन्द्रमसे स्वाहा प्रतिदृश्यायै स्वाहा अहोरात्रेभ्यः स्वाहा मासेभ्यः स्वाहा मासेभ्यः स्वाहा ऋतुभ्यः स्वाहा संवत्सराय स्वाहा अन्ये स्वाहा रात्रियै स्वाहा अधिमुक्त्यै स्वाहा उषसे स्वाहा व्युष्टै स्वाहा यूषुष्यै स्वाहा विचन्त्यै स्वाहा युष्कायै स्वाहा नक्षत्राय स्वाहोदेक्ष्यते स्वाहा उद्यते स्वाहोदिताय स्वाहा हरसे स्वाहा भरसे स्वाहा राजसे स्वाहा तेजसे स्वाहा तपसे स्वाहा ब्रह्मवर्चसाय स्वाहा सूर्याय स्वाहा नक्षत्रेभ्यः स्वाहा प्रतिष्ठायै स्वाहा आदित्यै स्वाहा प्रतिष्ठायै स्वाहा विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहा नदिकामिनो अकारिशं विष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरत्प्रणहायुं शिराय आपोहिष्टाभ्यो भुवस्तानभूज्ये ददातन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य वाजे देहनः उशतीरिव मातरः तस्मादरण्यमामवो यस्य क्षयाय जिन्वत आपो जनयनादनः उदुत्तमं वर्णपाशमस्मदवालनं विमध्यमग्रश्चराय अतापयमादित्यव्रतेकवानागसो अदितये स्याम अस्सब्नाद्यां वृषभो अन्तरिक्षममीनपरिमाणं पृथिव्या आसीदद्विश्वा भुवनानि सम्राट् विश्वेतानि वरुणस्य व्रतानि यत्किञ्चेदं वर्णदैव्ये जने विद्रोहं मनुष्याश्चरामसि अतिचितीयत्रवधर्मायुयोऽपि ममानस्तस्मादेन सो देवरीरिषः किलवासो यत्रिपुर्नदीवि यद्वागा सत्यमुदयन्न विद्म सर्वाता विश्यशितिरेव देवायादेस्याम वरुणप्रियासः अवये हेडो वरुणनमो विरवयज्ञे विरीमहे अभिर्भिः
क्षयन् समस्यवसुप्रचेतो राजन्येनागुं शिष्यस्तरकृतानि तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोध्योषकुं समान आयुप्रमोषीः हिरण्यवर्णाश्रयः पावकाया सुजातः कश्यपो यास्विन्द्रः अग्नियागत्वन्दरे विरूपास्तान आपश्यग्स्यो नाभवन्तो या सागुं राजा वरुणो याति मध्ये सत्यान्कृते अवश्यं जनानां मधुश्चुतशुचयो या पावकास्तान आपश्यग्स्यो नाभवन्तो यासान् देवादिभिः कृण्वन्ति वक्षय्या अन्तरिक्षे बहुधा भवन्ति या पृथिवीं पयसोन्दन्ति शुक्रास्तान आपश्यग्स्यो नाभवन्तो शिवेन मा चक्षुषा पश्यता पश्यवया तनुवोपस्तु च तत्त्वचं मे सर्वागुं अग्निगुं रक्षुषतो हुवे वो मयि वर्चो बलमोजो निदत्ता पवमानः सुवर्जनः पवित्रेण विचर्षणिः यः पोदास पुनातु मां पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मां शुक्रेण देवदीद्यत् अग्ने कृत्वा क्रतुगुणनो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उवाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनदी देव्यागात् यस्यै बह्वीशतनुवो वीतपृष्ठाः तया मदन्तः सतमाद्येषु वयग्रस्यामपतयोरयीनां वैश्वानरो रश्मिर्मा पुनातो वातप्राणेने शिरोमयोः द्यावा पृथिवी पयसा पयोभिः वृतापरी यज्ञिये मा पुनीतां बृहद्भिः सवितस्त्रिभिः वरशिष्टैर्देवमन्नभिः अग्ने दक्षैः पुनाहि मां येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानेरद्येति विषभिः संवृतकुं रसं सर्वगुं सबूतमश्नाति स्वदितं मातरिष्मणा पावमानीर्यो अद्येति विषभिः संवृतकुं रसं तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मदोदकं पावमानी स्वस्तेनीः सुदुराहि पयस्वतीः ऋषभिः संवृतो रसः ब्राह्मणे स्वमृतगुं हितं पावमानीर्दिशन्तु नः इमं लोकमतो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समावृताः पावमानी स्वस्तयनीः सुदुराहि कृतश्च्युतः ऋषभिः संवृतो रसः ब्राह्मणे स्वमृतगुं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा राजापत्यं पवित्रं शतोद्यामगुं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रः सुनीति समा पुनादो सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रभृणाभिः पुनादु मा जातवेदा मूर्धयन्ता पुनादो भूर्भुवस्वः तच्छय्यो रावणीमहे गातुं यज्ञाय गातुं यज्ञपदे दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्ति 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 यो ब्रह्मा ब्रह्मण उज्जहार प्राणैश्चिरकृतिवासा पिनाकी ईशानो देवः स न आयुर्ददातु तस्मै जुहोमि हविषा कृतेन विभ्राजमानः शरीरस्य मध्यात् रोचमानो घर्मरुचिर्य आगात् समृत्युपाशानमनुज्य घोरानिमायुषेणो कृतमन्तु देवः ब्रह्मज्योतिर्ब्रह्मपत्नीषु गर्भं यमाददात् पुरुरूपं जयन्तं सुवर्णर्मग्रहमग्रमच्चिन्तमायुषे वर्धयामो कृतेन श्रियं लक्ष्मीमौबलामविगां षष्ठीं जयामिन्द्रसेनेत्यदाहुः तां विद्यां ब्रह्मयोनिगुं स्वरूपामिहायुषे तर्पयामो कृतेन दाक्षायण्यः सर्वयोन्यः सहस्रशो विश्वरूपा विरूपाः वसूनवः सपदयः सयूज्या आयुषेणो कृतमिदं जुषन्तां दिव्यागणा बहुरूपाः पुराणा आयुश्चिनो न प्रवर्तन्तु वीरान् तेभ्यो जुहोमि बहुधा कृतेन मानः प्रजागुं वीरिशो मोदवीरान् एकः पुरस्ताद्यैदं बभूव यतो बभूव भुवनस्य गोपाः यमप्येति भुवनगुं सां पराये सनोऽकृतमिहायुषे केतु देवः वसून् रुद्रान् विद्यान् मरुतो दशाद्यान् भृगून् यक्ष
गन्धर्वागिश्च पितृगिश्च विश्वान् गुरून् सर्वागिष्ठाङ्गिरसोद सर्वान् मृगन् भूत्वा स्वायुष्यामयाम शश्वत् विष्णो त्वन्नो अन्तमशर्म यच्च सनन्त्य प्रदेधारामदुश्च्युत उत्सन्दु हृदये अक्षिरम् ॐ शान्ति शान्ति शान्तिः जातवेदसे सुनवामसो मराति यतो निदहाति वेदः सनः परिषदति दुर्गाणि विश्वानामेव सिन्धुं दुरिताद्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाः दुर्गां देवीं चरणमहं प्रपद्ये सुदर्शनरसेनः अग्ने त्वं पारयानव्यो अस्मान् स्वस्ति विरति दुर्गाणि विश्वाः ऊश्च पृथ्वी बहुलान उर्वी भवातोकायतनयाय संयोः विश्वानि नो दुर्गः यादवेदस्सिन्धुन्ननावातुरिदादिपर्षि अग्ने अत्रिवर्मनसा गृणानोऽस्माकं बोध्यविदातनूनां वृतनादितकुं सहमानमुग्रमग्निकुं कुमेव परमात् सदस्तात् सनः परिषदति दुर्गाणि विश्वाश्यामद्देवो दुर्गात्यग्निः प्रत्नोषिकमीड्यो अध्वरेषु सनाच्चहोदानं यश्च सत्सि स्वाञ्चाग्ने कलुवं विप्रयस्वास्मभ्यञ्जसौपगमाय जस्व गोभिर्जुष्टमयिषो निषिक्तन्तवेत्र विष्णोरनुसञ्चरेम नागस्य पृष्ठमपि संवसानो वैष्णवीं लोकैकमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् हिरण्यवर्णां हरिणीं सुवर्णरजतसरजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषाणहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीं वहपये श्रीर्मा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं चरणमहं प्रपद्ये लक्ष्मीर्मेन शिवां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसान्तन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैमां देवसः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुक्तिभासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नुत मे गृहात् गन्धद्वारां दुरादर्शान् नित्यपुष्टान् करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियं मणसर्काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमनस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आवसृजन्तु स्निग्धानि चिक्लैतव समे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां यष्करिणीं वृष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यष्करिणीं पुष्टिं पिङ्गलां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्रपूतं गावो दास्योश्वान् विदेयं पुरुषाणां महादेवे च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् मेधा देवी दुषमाणा नागात् विश्वाची भद्रासु मनस्यमाना त्वया दुष्टानुदमाना दुर्गान् बृहत्पदेम विदधे सुवीराः त्वया दुष्टऋषिर्भवति देवि त्वया ब्रह्मागत श्रीरुतत्वया त्वया दुष्टश्चित्रं विन्दते वसुसानो जुषस्वद्रविणो न मेधे मेधां महीन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना उभावा दत्तां पुष्करस्कजा अप्सरासु जया मेधा गन्धर्वेषु जयन्मनः दैवी मेधा सरस्वती सामा मेधा सुरविर्जुषदातु स्वाहा आमा मेधा सुरविर्विश्वरूपा हिरण्यवर्णा जगदीजगम्या ऊर्जस्वती पयसा बिम्बमाना सामा मेधा सुप्रतीका जुषन्ताम् मयि मेधां मयि प्रजां मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजां मयि इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो प्राजो ददातु
हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। ओम शांति शांति शांति। आविर्भीर्यदतो न भूनमाप्याय हरिगो वर्तमानः यदा स्तोतृभ्यो महिगोत्रारुजाति भूयिष्ठवाजो अददे स्याम ब्रह्म प्रावादिष्म तन्नो माहासीत्। ओम शांति शांति शांति। हरि ओम। यानि देशां देशानां श्रीकृष्णानुस्मरं प्रणम्यते कृष्णाय नमः। ನಾವು ಇದು ಇರ್ತದೆ ನಾವು ನಿಮಗೆ ನೇವೇ ಮಾಡೋದ್ರ ನೀವು ಕ್ಯಾನ್ ಬಿ ಫ್ರೀ ಅದು ಇಲ್ಲ wait from ಒಂದು ಟೂಮ್ ಬಂದ್ರೆ ನೇವೇ ತೆಗೆದುಕೊಂಡು ரொம்ப ப்ளீஸ் டோன்ட் நான் ஃபோட்டோ எடுத்துறேன். ரொம்ப எல்லாம் சேஞ்ச் பண்ணிக்காதீங்க. அப்பா சுவாமி சார் இந்த நிலத்தை உட்காந்துருக்கேன் இதுதான் இங்கே வாங்குவாங்க. இப்போ என்ன பிரம்மசூத்திரம் போயிடு நிலத்தை உட்காரப்படாது. சில்னஸ் இல்லை நிலத்தை உட்காரப்படாது.